जय जय श्री सुदर्शन। इदु भूस्तुति स्टेप 1। श्रीमान् वेंकटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। संकल्पकल्पलतिकाम् अवधिं क्षमायाः स्वेच्छावराह महिषीं सुलभानुकंपाम् विश्वस्य मातरम् अकिंचन कामधेनुम् विश्वंभराम् अशरणः शरणं प्रपद्ये त्वां व्याहृतिः प्रथमतः प्रणवः प्रियं ते संवेदयति अखिलमन्त्रगणस्तमेव इत्थं प्रतीतविभवाम् इतरेष्विदानीम् स्तोतुं यथावदवने कयिवार्हते त्वाम् नित्यं हिताहित विपर्ययबद्धभावे त्वद्वीक्षणैकविनिवर्त्य बहुव्यपाये मुग्धाक्षरैरखिलधारिणी मोदमाना
मातस्तनन्धय धियं मातस्तनन्धय धियं मातस्तनन्धय धियं मयि वर्तयेथाः मयि वर्तयेथाः मयि वर्तयेथाः संकल्पकिंकर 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 चराचरचक्रवालं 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 सर्वातिशायिनं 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 अनन्तशयस्य पुंसः अनन्तशयस्य पुंसः अनन्तशयस्य पुंसः भूमानमात्मविभवैः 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 पुनरुक्तयन्ति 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 वाचाम् अभूमिरपि वाचाम् अभूमिरपि वाचाम् अभूमिरपि भूमिरसि त्वमेका भूमिरसि त्वमेका भूमिरसि त्वमेका वेदस्तृणावधि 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 विहारपरिच्छदं ते विहारपरिच्छदं ते विहारपरिच्छदं ते विश्वं चराचरतया विश्वं चराचरतया विश्वं चराचरतया व्यतिभिद्यमानं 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 अम्बत्वदाश्रिततया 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 परिपोषयन्ति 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 विश्वम्भरस्य दयितासि विश्वम्भरस्य दयितासि विश्वम्भरस्य दयितासि तदेकनामा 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 सर्वं सहेति सर्वं सहेति सर्वं सहेति अवनिरित्य चलेति मातः अवनिरित्य चलेति मातः अवनिरित्य चलेति मातः विश्वम्भरेति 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 विपुलेति वसुन्धरेति विपुलेति वसुन्धरेति विपुलेति वसुन्धरेति अन्यानि चान्यविमुखानि अन्यानि चान्यविमुखानि अन्यानि चान्यविमुखानि अभिधानवृत्त्या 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 नामान्यमूनि कथयन्ति नामान्यमूनि कथयन्ति नामान्यमूनि कथयन्ति तवानुभावम्
तवानुभावम् तवानुभावम् तापान् क्षिपन् प्रसविता तापान् क्षिपन् प्रसविता तापान् क्षिपन् प्रसविता सुमनो गणानां सुमनो गणानां सुमनो गणानां प्रच्छाय शीतलतलः प्रच्छाय शीतलतलः प्रच्छाय शीतलतलः प्रदिशन् फलानि प्रदिशन् फलानि प्रदिशन् फलानि त्वत्सङ्गमाद्भवति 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 माधविलब्धपोषः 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 शाखाशतैरधिगतः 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 हरिचन्दनोऽसौ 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 स्मेरेण वर्धितरसस्य स्मेरेण वर्धितरसस्य स्मेरेण वर्धितरसस्य मुखेन्दुना ते मुखेन्दुना ते मुखेन्दुना ते निस्पन्दतां विजहतः निस्पन्दतां विजहतः निस्पन्दतां विजहतः निजया प्रकृत्या निजया प्रकृत्या निजया प्रकृत्या विश्रान्तिभूमिरसि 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 तत्त्वतरङ्गपङ्क्तेः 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 वेलेव विष्णुजलधेः वेलेव विष्णुजलधेः वेलेव विष्णुजलधेः अपृथग्भवन्ति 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 स्वाभाविकेव सुमति स्वाभाविकेव सुमति स्वाभाविकेव सुमति श्रुतिभिर्विभाव्ये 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 पत्युर्महिम्नि भवति पत्युर्महिम्नि भवति पत्युर्महिम्नि भवति प्रतिपन्नवासां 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 शङ्के विमानवहन शङ्के विमानवहन शङ्के विमानवहन प्रतिमा समानाः प्रतिमा समानाः प्रतिमा समानाः स्तम्भेरमप्रभृतयोऽपि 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 वहन्ति सत्त्वाः वहन्ति सत्त्वाः वहन्ति सत्त्वाः
सम्भावयन्मधुरिपुः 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 प्रणयानुरोधात् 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 वक्षस्थलेन वरुणालय वक्षस्थलेन वरुणालय वक्षस्थलेन वरुणालय राजकन्यां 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 विश्वम्भरे बहुमुख विश्वम्भरे बहुमुख विश्वम्भरे बहुमुख प्रतिपन्नभोगः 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 शेषात्मना तु भवति शेषात्मना तु भवति शेषात्मना तु भवति शिरसा दधाति शिरसा दधाति शिरसा दधाति क्रीडावराहदयिते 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 कृतिनः क्षितीन्द्राः कृतिनः क्षितीन्द्राः कृतिनः क्षितीन्द्राः सङ्क्रन्दनस्तदितरेऽपि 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 दिशामधीशाः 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 आमोदयन्ति भुवनानि आमोदयन्ति भुवनानि आमोदयन्ति भुवनानि अलिकाश्रितानाम् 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 अम्बत्वदङ्घ्रिरजसाम् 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 परिणामभेदैः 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 भूतेषु यत्त्वदभिमान भूतेषु यत्त्वदभिमान भूतेषु यत्त्वदभिमान विशेषपात्रम् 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 पोषं तदेव पोषं तदेव पोषं तदेव भजतीति विभावयन्तः भजतीति विभावयन्तः भजतीति विभावयन्तः भूतं प्रभूतगुण भूतं प्रभूतगुण भूतं प्रभूतगुण पञ्चकमाद्यमेतत् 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 प्रायो निदर्शनतया प्रायो निदर्शनतया प्रायो निदर्शनतया प्रतिपादयन्ति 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 कान्तस्तवैष करुणा कान्तस्तवैष करुणा कान्तस्तवैष करुणा जलधिः प्रजानां जलधिः प्रजानां
जलधिः प्रजानाम् आज्ञातिलङ्घनवशात् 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 उपजातरोषः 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 अह्नाय विश्वजननी अह्नाय विश्वजननी अह्नाय विश्वजननी क्षमया भवत्या क्षमया भवत्या क्षमया भवत्या सर्वावगाहनसहाम् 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 उपयात्यवस्थाम् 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 आश्वासनाय जगताम् आश्वासनाय जगताम् आश्वासनाय जगताम् पुरुषे परस्मिन् पुरुषे परस्मिन् पुरुषे परस्मिन् आपन्नरक्षणदशाम् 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 अभिनेतु कामे अभिनेतु कामे अभिनेतु कामे अन्तर्हितेतरगुणात् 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 अबलास्वभावात् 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 औदन्वते पयसि औदन्वते पयसि औदन्वते पयसि मज्जनमभ्यनैषीः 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 पूर्वं वराहवपुषा पूर्वं वराहवपुषा पूर्वं वराहवपुषा पुरुषोत्तमेन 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 प्रीतेन भोगिसदने प्रीतेन भोगिसदने प्रीतेन भोगिसदने समुदीक्षितायाः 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 पादाहताः प्रलय पादाहताः प्रलय पादाहताः प्रलय वारिधयस्तवासन् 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 उद्वाहमङ्गलविधेः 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 उचितामृदङ्गाः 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 व्योमातिलङ्घिनि विभोः व्योमातिलङ्घिनि विभोः व्योमातिलङ्घिनि विभोः प्रलयाम्बुराशौ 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 वेषन्तलेश इव वेषन्तलेश इव वेषन्तलेश इव मातुमशक्यमूर्तेः मातुमशक्यमूर्तेः
मातुमशक्यमूर्तेः मातुमशक्यमूर्तेः सद्यः समुद्रवसने सद्यः समुद्रवसने सद्यः समुद्रवसने सरसैरकार्षीः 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 आनन्दसागरम् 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 अपारमपाङ्गपातैः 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 दंश्राविदारित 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 महासुरशोणिताङ्कैः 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 अङ्गैः प्रियस्तव दधे अङ्गैः प्रियस्तव दधे अङ्गैः प्रियस्तव दधे परिरम्भलीलाम् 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 सा ते पयोधिजलकेली सा ते पयोधिजलकेली सा ते पयोधिजलकेली समुत्थितायाः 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 सैरन्ध्रिकेव विदधे सैरन्ध्रिकेव विदधे सैरन्ध्रिकेव विदधे नवमङ्गरागम् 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 अन्योन्यसंवलन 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 जृम्भिततूर्यघोषैः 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 संवर्तसिन्धुसलिलैः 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 विहिताभिषेका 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 एकातपत्रयसि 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 विश्वमिदं गुणैः स्वैः विश्वमिदं गुणैः स्वैः विश्वमिदं गुणैः स्वैः अध्यास्य भर्तुः अध्यास्य भर्तुः अध्यास्य भर्तुः अधिकोन्नतमं स पीठम् अधिकोन्नतमं स पीठम् अधिकोन्नतमं स पीठम् भर्तुस्तमालरुचिरे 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 भुजमध्यभागे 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 पर्यायमौक्तिकवती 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 पुरुषतैः पयोधेः पुरुषतैः पयोधेः पुरुषतैः पयोधेः तापानुबन्धशमनी तापानुबन्धशमनी तापानुबन्धशमनी
जगतां त्रयाणां जगतां त्रयाणां जगतां त्रयाणां तारापथे स्फुरसि तारापथे स्फुरसि तारापथे स्फुरसि तारकिता निषेव तारकिता निषेव तारकिता निषेव आसक्तवासव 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 शरासनपल्लवैस्त्वां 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 संवृद्धये शुभतटिद्गुण संवृद्धये शुभतटिद्गुण संवृद्धये शुभतटिद्गुण जालरम्यैः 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 देवेश दिव्यमहिषीं देवेश दिव्यमहिषीं देवेश दिव्यमहिषीं धृतसिन्धुतोयैः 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 जीमूतरत्नकलशैः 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 अभिषिञ्चति द्यौः अभिषिञ्चति द्यौः अभिषिञ्चति द्यौः आविर्मदैरमरदन्तिभिः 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 उह्यमानाम् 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 रत्नाकरेण रुचिराम् रत्नाकरेण रुचिराम् रत्नाकरेण रुचिराम् रशनागुणेन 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 मातस्त्रिलोकजननीं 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 वनमालिनीं त्वां वनमालिनीं त्वां वनमालिनीं त्वां मायावराहमहिषीं मायावराहमहिषीं मायावराहमहिषीम् अवयन्ति सन्तः अवयन्ति सन्तः अवयन्ति सन्तः निष्कण्टकप्रशमयोग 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 निषेवणीयां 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 छायाविशेषपरिभूत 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 समस्ततापां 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 स्वर्गापवर्गसरणिं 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 भवतीं उषन्ति भवतीं उषन्ति भवतीं उषन्ति स्वच्छन्दसूकरवधूं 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 अवधूतपङ्काम्
अवधूतपङ्काम् अवधूतपङ्काम् गण्डोज्ज्वलां गहनकुन्तल गण्डोज्ज्वलां गहनकुन्तल गण्डोज्ज्वलां गहनकुन्तल दर्शनीयां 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 शैलस्तनीं तरलनिर्झर शैलस्तनीं तरलनिर्झर शैलस्तनीं तरलनिर्झर लम्बहारां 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 श्यामां स्वतस्त्रियुग श्यामां स्वतस्त्रियुग श्यामां स्वतस्त्रियुग सूकरगेहिनि त्वं सूकरगेहिनि त्वं सूकरगेहिनि त्वं व्यक्तिं समुद्रवसना व्यक्तिं समुद्रवसना व्यक्तिं समुद्रवसना उभयीं बिभर्षि उभयीं बिभर्षि उभयीं बिभर्षि निस्संशयैर्निगमसीमनि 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 विष्णुपत्नी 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 प्रख्यापितं भृगुमुखैः प्रख्यापितं भृगुमुखैः प्रख्यापितं भृगुमुखैः मुनिभिः प्रतीतैः मुनिभिः प्रतीतैः मुनिभिः प्रतीतैः पश्यन्त्यनन्यफरधी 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 रससंस्कृतेन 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 सन्तः समाधिनयनेन सन्तः समाधिनयनेन सन्तः समाधिनयनेन तवानुभावं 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 संचोदिता करुणया संचोदिता करुणया संचोदिता करुणया चतुरः पुमर्थान् चतुरः पुमर्थान् चतुरः पुमर्थान् व्यातन्वती विविधमन्त्र व्यातन्वती विविधमन्त्र व्यातन्वती विविधमन्त्र गणोपगीता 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 सञ्चिन्त्यसे वसुमती सञ्चिन्त्यसे वसुमती सञ्चिन्त्यसे वसुमती स्थिरभक्तिबन्धैः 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 अन्तर्बहिश्च बहुधा अन्तर्बहिश्च बहुधा अन्तर्बहिश्च बहुधा प्रणिधानदक्षैः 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 क्रीडागृहीत क्रीडागृहीत क्रीडागृहीत
कमलादिविशेषचिह्नाम् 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 विश्राणिताभयकराम् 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 वसुधे सभूतिम् वसुधे सभूतिम् वसुधे सभूतिम् दौर्गत्यदुर्विषविनाश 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 सुधानदीं त्वां सुधानदीं त्वां सुधानदीं त्वां सञ्चिन्तयन् हि लभते सञ्चिन्तयन् हि लभते सञ्चिन्तयन् हि लभते धनदाधिकारम् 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 उद्वेलकल्मष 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 परं परितादमर्षात् परं परितादमर्षात् परं परितादमर्षात् उत्तंसितेन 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 हरिमञ्जलिनाप्यदृश्यम् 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 आकस्मिकोऽयम् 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 अधिगम्य यति प्रजानाम् अधिगम्य यति प्रजानाम् अधिगम्य यति प्रजानाम् अम्ब त्वदीयकरुणा अम्ब त्वदीयकरुणा अम्ब त्वदीयकरुणा परिणामयेव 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 प्रत्येकमब्दनियुतैः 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 अपि दुर्व्यपोहात् अपि दुर्व्यपोहात् अपि दुर्व्यपोहात् प्राप्ते विपाकसमये प्राप्ते विपाकसमये प्राप्ते विपाकसमये जनितानुतापात् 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 नित्यापराधनिवहात् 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 चकितस्य जन्तोः चकितस्य जन्तोः चकितस्य जन्तोः गन्तुं मुकुन्दचरणौ गन्तुं मुकुन्दचरणौ गन्तुं मुकुन्दचरणौ शरणं क्षमे त्वं शरणं क्षमे त्वं शरणं क्षमे त्वं त्राणाभिसन्धिसुभगेऽपि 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 सदा मुकुन्दे सदा मुकुन्दे सदा मुकुन्दे संसारतन्त्रवहनेन
संसारतन्त्रवहनेन संसारतन्त्रवहनेन विलम्बमाने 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 रक्षाविधौ तनुभृताम् रक्षाविधौ तनुभृताम् रक्षाविधौ तनुभृताम् अनघानुकम्पा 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 मातः स्वयं वितनुषे मातः स्वयं वितनुषे मातः स्वयं वितनुषे महतीमपेक्षाम् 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 धर्मद्रुहं सकलदुष्कृति धर्मद्रुहं सकलदुष्कृति धर्मद्रुहं सकलदुष्कृति सार्वभौमं सार्वभौमं सार्वभौमम् आत्मानभिज्ञम् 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 अनुतापलवोज्झितं माम् अनुतापलवोज्झितं माम् अनुतापलवोज्झितं माम् वैतानसूकरपतेः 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 चरणारविन्दे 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 सर्वं सहेननु सर्वं सहेननु सर्वं सहेननु समर्पयितुं क्षमात्वं समर्पयितुं क्षमात्वं समर्पयितुं क्षमात्वं तापत्रयीं निरवधिं तापत्रयीं निरवधिं तापत्रयीं निरवधिं भवती दयार्द्राः भवती दयार्द्राः भवती दयार्द्राः संसारघर्मजनितां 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 सपदे क्षिपन्तः सपदे क्षिपन्तः सपदे क्षिपन्तः मातर्भजन्तु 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 मधुरामृतवर्षमैत्री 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 मायावराहदयिते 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 मयि ते कटाक्षाः मयि ते कटाक्षाः मयि ते कटाक्षाः पत्युर्दक्षिणपाणिपङ्कजपुटे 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 विन्यस्तपादाम्बुजा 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 वामं पन्नगसार्वभौमसदृशं वामं पन्नगसार्वभौमसदृशं वामं पन्नगसार्वभौमसदृशं
पर्यङ्कयन्ती भुजम् पर्यङ्कयन्ती भुजम् पर्यङ्कयन्ती भुजम् पौत्रस्पर्शलसत्कपोलफलका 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 फुल्लारविन्देक्षणा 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 सा मे पुष्यतु मङ्गलान्यनुदिनं सा मे पुष्यतु मङ्गलान्यनुदिनं सा मे पुष्यतु मङ्गलान्यनुदिनं सर्वाणि सर्वं सः सर्वाणि सर्वं सः सर्वाणि सर्वं सः अस्येषाना जगत इति या अस्येषाना जगत इति या अस्येषाना जगत इति या श्रूयते विष्णुपत्नी श्रूयते विष्णुपत्नी श्रूयते विष्णुपत्नी तस्याः स्तोत्रं विरचितम् इदं तस्याः स्तोत्रं विरचितम् इदं तस्याः स्तोत्रं विरचितम् इदं वेङ्कटेशेन भक्त्या वेङ्कटेशेन भक्त्या वेङ्कटेशेन भक्त्या श्रद्धा भक्ति प्रचय गुरुणा श्रद्धा भक्ति प्रचय गुरुणा श्रद्धा भक्ति प्रचय गुरुणा चेतसा संस्तुवानः चेतसा संस्तुवानः चेतसा संस्तुवानः यद्यत्काम्यं सपदि लभते यद्यत्काम्यं सपदि लभते यद्यत्काम्यं सपदि लभते तत्र तत्र प्रतिष्ठां तत्र तत्र प्रतिष्ठां तत्र तत्र प्रतिष्ठां कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। वादित्विपशिरोभङ्गपञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यश्चिरं विजयतां भुवि श्रीरामानुजसिद्धान्तनिर्धारणधुरन्धरः श्रीमते निगमान्तमहादेशिकाय नमः।